गच्छामः सर्वे मिलित्वा गच्छामः। यूयं किमिच्छत? वयं पुस्तकानि इच्छामः। एतानि पुस्तकानि पश्यतु। धन्यवादः। नमस्ते नमस्ते नमस्ते। भवतः आरोग्यं कथमस्ति? सम्यक् अस्ति। नेत्रे पीडा अस्ति, कासः अस्ति, उदरे पीडा अस्ति। भवान् प्रतिदिनं कदा स्वपिति? अहं प्रतिदिनं रात्रौ 12वादने स्वपिमि। तदा पर्यन्तं किं करोति? दूरदर्शनं पश्यामि। अतः एव नेत्रयोः पीडा भवति। भवान् दूरदर्शनं न पश्यतु। रात्रौ 9वादने स्वपतु। प्रातःकाले 4वादने जागतु। उदरे पीडा अस्ति, किमपि औषधं ददातु। भोजने किं स्वीकरोति भवान्? रोटिकाम्, अन्नं, रूपं, शाकं च स्वीकरोमि। भवान् आहारम् अधिकं खादति न खलु? कटुम् अधिकं खादति किम्? अहं भोजनप्रियः अपि कुटुमपि बहु इच्छामि। यदि भवान् आरोग्यम् इच्छति मिताहारं स्वीकरोतु। कटुं त्यजतु। उदरे ज्वलनं भवति, अपि शीतलपानीयं स्वीकर्तव्यम्। शीतलपानीयं कदापि न स्वीकरोतु। तदारोग्यं तस्य सेवनेन अस्माकं स्मृतिः विदेशं प्राप्नोति। अतः शीतलपानीयं त्यजतु। किं किं त्यक्तव्यं विस्तरेण वदतु। अतिकटुः, अति आम्लम्, अतितिक्तः पदार्थान् त्यजतु। शीतलपानीयं त्यजतु। चायं त्यजतु। मांसं, मीनम्, अण्डश्च त्यजतु। किं किं ग्राह्यं सात्विकं मिताहारं स्वीकरोतु। नारिकेलजलं पिबतु।